अंतरिक्षे मानव प्रेषणात् प्राक् भारतेन अद्य एकं अंतरिक्षयानं सम्प्रेषयिष्यते। श्रीहरिकोटा स्थितात् भारतीयान्तरिक्षानुसन्धानकेन्द्रात् प्रातः 8 वादने अंतरिक्षं प्रति प्रेषयिष्यते एतत् यानम्। उपग्रहे त्रुटिः स्यात् चेत् अंतरिक्षयात्रिणां कथं सुरक्षणं स्यात् इति अस्ति परीक्षणयानस्य उद्देश्यम्। ग्वालियर नगरे सिंधिया स्कूल इत्येतस्य विद्यालयस्य 25-अधिकैकशततमे स्थापना दिवस कार्यक्रमे अद्य सहभागितां समाचरेत् प्रधानमंत्री नरेंद्र मोदी। अश्वारोही छात्राः करिष्यन्ति प्रधानमन्त्रिणः स्वागतं। तत्र बहुउद्देशीय खेल परिसरस्य आधारशिलां स्थापयेत् प्रधानमन्त्री। नवंबर मासस्य 17 दिनाङ्के आयोजयिष्यमाणेभ्यः मध्यप्रदेश विधानसभा निर्वाचनेभ्यः अद्य अधिसूचना प्रकाशयिष्यते। तावत् मिजोरम राज्ये अपि भवेत् प्रत्याशिनां नामाङ्कनपत्राणाम् अन्वीक्षणम्। इस्राएल हमास संघर्षस्य अद्य 15 दिनानि व्यतीतानि। राफा क्रॉसिंग इत्यत्र निरुद्धानि ट्रकयानानि दृष्ट्वा संयुक्तराष्ट्रप्रमुखेन प्रकटिता चिन्ता। मिस्र गाजापट्टी यात्रावधौ एंटोनियो गुटेरेस उक्तवान् गाजावासिभ्यः जीवनरेखात्वेन सन्ति ट्रकयानानि एतानि। पाकिस्ताने दृश्यमानाः राजनीतिकगतिविध्यः। पूर्व प्रधानमन्त्रिणः नवाज शरीफस्य सऊदी अरबतः 4 वर्षानन्तरं देशे प्रत्यावर्तनं सम्भवम्। क्रिकेट विश्व चषक प्रतियोगितायां खेलिष्यते स्पर्धाद्वयमद्य। श्रीलंका नीदरलैंड दलेन सममेव इंग्लैंड दक्षिण अफ्रीका दलयोः मध्ये स्पर्धा। तावत् गतदिने क्रीडिते द्वन्द्वे ऑस्ट्रेलिया दलेन 62 धावनाङ्कैः पाकिस्तानं पराभूतमासीत्। मंदिरेषु आस्था उल्लासभावः। नवरात्रे अद्य महासप्तम्याः अवसरे विधीयमानाः मातुः कालरात्रि इत्येतस्याः पूजनम्। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तृतीकृताः। गगनयानाभियानस्य अन्तर्गतम् अन्तरिक्षे मानवप्रेषणात् प्राक् भारतम् अद्य एकं अंतरिक्षयानं सम्प्रेषयेत्। एतत् अंतरिक्षयानम् अद्य श्रीहरिकोटा स्थितात् भारतीय अंतरिक्षानुसन्धानकेन्द्रात् प्रातः 8 वादने अंतरिक्षं प्रति प्रेषयिष्यते। एतेन परीक्षणेन ज्ञास्यते यत् उपग्रहे त्रुटिः स्यात् चेत् अंतरिक्षयात्रिणः कथं सुरक्षिताः भवितुमर्हन्ति इति। परीक्षणमिदं सफलं भवति चेत् अन्येभ्यः मानवेतर अभियानेभ्यः मार्गः प्रशस्तः स्यात्, यत्र आगामि वर्षे अंतरिक्षे रोबोट इत्येतस्य सम्प्रेषणमपि समाहितमस्ति। पृथिव्याः अधः स्थिते कक्षे अंतरिक्षयात्रित्रयं नीत्वा मानवाभियानम् अपि एतादृक् परीक्षण अनन्तरमेव प्रेषयिष्यते। प्रधानमंत्री नरेंद्र मोदी अद्य ग्वालियर नगरे सिंधिया स्कूल इत्येतस्य विद्यालयस्य 25-अधिकैकशततमे स्थापना दिवस कार्यक्रमे सहभागितां समाचरेत्। कार्यक्रमावधौ प्रधानमंत्री विद्यालये बहुउद्देशीय खेल परिसरस्य आधारशिलां स्थापयेत्। अथ प्रतिष्ठितेभ्यः पूर्वछात्रेभ्यः शीर्षोपलब्धिप्राप्तेभ्यः जनेभ्यः विद्यालयस्य वार्षिकं पुरस्कारं प्रदद्यात्। अत्रावसरे प्रधानमंत्री एकां सभामपि सम्बोधयेत्। ध्येयं यत् ऐतिहासिके ग्वालियर इत्याख्ये दुर्गे स्थितस्य सिंधिया विद्यालयस्य स्थापना गतं 2 शताब्दीपूर्वं 97तमे वर्षे विहिता आसीत्। पंचराज्येषु विधानसभा निर्वाचनानि सन्ति। मध्यप्रदेश विधानसभा निर्वाचनार्थम् अद्य अधिसूचना ख्यापयिष्यते। राज्यस्य सर्वेषु 30-अधिकैक-200 आसन्देषु नवंबर मासस्य 17 दिनाङ्के मतदानं भविष्यति। तत्रैव डिसेम्बर मासस्य 3 दिनाङ्के मध्यप्रदेशे मतगणना भविष्यति। एतेन सममेव मिजोरम विधानसभा निर्वाचनेभ्यः अपि अद्य प्रत्याशिनां नामाङ्कनं
पत्राणाम् अन्वीक्षणं भवेत्। नामाङ्कनपत्रपञ्जीकरणस्य अद्य अन्तिमे गते च दिने 74,100 प्रत्याशिनः नामाङ्कनं पञ्जीकृतवन्तः। मुख्यमन्त्री जोरमथंगाः आइजोल पूर्वतः नामाङ्कनपत्रं पूरितवान्। तत्रैव 10,000 महिला प्रत्याशिनः अपि नामाङ्कनपत्राणि पूरितवन्तः। ध्येयं यत् 40 सदस्यात्मकाय मिजोरम विधानसभा निर्वाचनाय नवंबर मासस्य 7 दिनाङ्के मतदानं स्यात्। प्रधानमंत्री नरेंद्र मोदी उत्तर प्रदेशस्य साहिबाबाद रैपिडेक्स रेल स्थानके दिल्ली गाजियाबाद मेरठ क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः वीथ्याः प्राथमिकताखण्डम् उद्घाटितवान्। प्रधानमंत्री 19,200 मार्च मासस्य 8 दिनाङ्के दिल्ली गाजियाबाद मेरठ वीथ्याः आधारशिलां स्थापितवान् आसीत्। प्रथमायाः क्षेत्रगत द्रुतगामी परागमन व्यवस्थायाः विकासेन आर्थिकक्रियाकलापाः वर्धयिष्यन्ति। एतया वस्तुतः आजीविकायाः, शिक्षायाः, स्वास्थ्यसेवायाः च अवसराणाम् अधिकाधिक उत्पादनं सम्भवेत्। सहैव वायुप्रदूषणस्तरे अपि महती न्यूनता आपादयिष्यते। प्रधानमंत्री मोदी क्षेत्रगत द्रुतगामी पारगमन व्यवस्थायाः शुभारम्भेण सह साहिबाबादं दुहाई डिपो इत्येतस्मात् स्थानकात् संयोजकं रैपिडेक्स रेलयानमपि हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तितवान्। प्रधानमन्त्रिणा साहिबाबादात् दुहाई पर्यन्तं RRTS रेलयानेन कृतम्। अस्मिन् अवधौ प्रधानमन्त्री विद्यालय छात्रैः सह रेलकर्मिभिः सह संवादम् अपि कृतवान्। आगामी विधानसभा निर्वाचनानि आलक्ष्य भाजपादलस्य केन्द्रीय निर्वाचन समित्याः दिल्ल्याम् उपवेशनम् अभवत्। उपवेशने प्रधानमन्त्री नरेंद्र मोदी, दलाध्यक्षः JP नड्डा, दलस्य वरिष्ठनेतारः अपि उपस्थिताः आसन्। मध्यप्रदेश निर्वाचनार्थम् उपवेशने नरेंद्र सिंह तोमरः, मुख्यमंत्री शिवराज सिंह चौहानः, देवेंद्र फडणवीसः अपि उपस्थिताः आसन्। उपवेशने मध्यप्रदेश विधानसभा निर्वाचनेषु मन्थनं कृतम्। राजस्थान निर्वाचनानि उद्दिश्य भाजपादलस्य केन्द्रीय निर्वाचन समित्याः उपवेशने प्रधानमंत्री नरेंद्र मोदी, गृहमंत्री अमित शाह, भाजपादलाध्यक्षः JP नड्डा, रक्षामंत्री राजनाथ सिंह अपि उपस्थिताः आसन्। उपवेशने राजस्थानस्य पूर्व मुख्यमंत्री पदासीना वसुंधरा राजे, अर्जुनराम मेघवालः, प्रह्लाद जोशी सम्मिलिताः आसन्। अधुना अल्पविरामस्य कालः, पुनर्मिलामः। मैं क्या जी, सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। पुनरपि स्वागतम्। प्रधानमंत्री मोदी साहिबाबाद नगरे एकस्य सार्वजनिककार्यक्रमस्य अध्यक्षतां कृतवान्। तत्र जनसभामपि सम्बोधितवान्। प्रधानमन्त्रिणा मोदिना नूतनं नमो रेलयानं नारीशक्तेः प्रतीकत्वेन ख्यापितवान्। तेन उक्तं यत् देशस्य प्रथमाय नमो रेलयानाय मातुः कात्यायन्याः आशीर्वादः सम्प्राप्तः। प्रधानमंत्री उक्तवान् यत् देशः अन्तरिक्षक्षेत्रे अपि तीव्रतया वर्धते। आगामिकाले भारतं चन्द्रे मानवं प्रेषयितुं सक्षमं भविष्यति। अस्यां दिशि कार्यसंरचनां विधीयते। संबोधनात् पूर्वं तत्रोपस्थिताः जनाः प्रधानमन्त्रिणः मोदिनः सोत्साहपूर्वकं स्वागतं विहितवन्तः। बृहत् संख्यायाम् उपस्थितजनैः प्रधानमन्त्रिणः मोदिनः अभिवादनमपि विहितम्। इस्राएल हमास संघर्षस्य अद्य 15 दिनानि व्यतीतानि। अत्रान्तरे संयुक्तराष्ट्रप्रमुखः एंटोनियो गुटेरेस इत्येषः गाजास्थले निरुद्धेभ्यः जनेभ्यः यथाशीघ्रं मानवीयसहायतां सम्प्रेषयितुं निवेदितवान् अस्ति। राफा क्रॉसिंग इत्यत्र निरुद्धानि ट्रक यानानि दृष्ट्वा संयुक्तराष्ट्रप्रमुखः चिन्तां प्रकटितवान्। अथ मिस्र गाजापट्टी यात्रावधौ एंटोनियो गुटेरेस उक्तवान् यत् गाजावासिभ्यः जीवनरेखात्वेन सन्ति ट्रक यानानि एतानि।
पाकिस्ताने राजनीतिकगतिविध्यः दृश्यमानाः सन्ति तावत् पूर्वप्रधानमन्त्रिणः नवाज़ शरीफस्य सऊदी अरब्तः 4 वर्षानन्तरम् अद्य देशे प्रत्यावर्तनं सम्भवमस्ति। इस्लामाबाद उच्चतमन्यायालयेन तदीयः देशे प्रत्यावर्तमार्गः सुरक्षितः अस्ति। एतदर्थं पाकिस्ताने सुदृढसुरक्षाव्यवस्थाः प्रकल्पिताः सन्ति। प्रियवीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य प्रसारणम् अद्य शनिवासरे सायं 6:30 भविष्यति। अस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।